निशम्य नदनो नादं वानरास्ते समन्दत बभूरुसुका सर्वे सुहृददर्शनकाङ्क्षिणः जाम्बवान् तु हरिश्रेष्ठ प्रीतिसंहृष्टमानसः उपामन्तर्य हरीन् शर्वान् निदं वचनमब्रवीत् सर्वथा कृतकार्योऽसौ हनुमान् नात्र संशयः न हयस्या अकृतकार्यस्य नाद एवं विधो भवेत् तस्य बाहुर्वेगं च निनादं च महात्मनः निशम्य हरयो सृष्टा समुद्भेदु स्ततस्तत ते नगाक्राणि चिगराचिक्कराणि च बृहृष्टा समबध्यन्त हनुमन्तं तित्रुषवः ते प्रीतोपादभक्रेषु गृह्यश्चागा सुपिष्पितः वासां प्रसाकाश्च समाविद्यन्त वानरः गिरिगरस्वर संलीनो यदा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः तमब्रकणसङ्गाश मपावदन्तं महाकपिं दृष्ट्वा ते वानरा सर्वे तस्तु प्रज्ञाजलयस्तथा तदस्तु वेगवांस्तस्य गिरेर्गिरिनिबकविः निबबाध महेन्द्रस्य शिखरे पादपाकुले हर्षणो भूर्यमानसौ रम्ये पर्वतनिर्झरे छिन्नभक्ष इवाकाशात् पबादधरणीधरः